ग्रीक् पुराणकथा रूपधरस्य प्रवासः। रूपधरेण करणीयानि कार्याणि समाप्तप्रायाणि आसन्। पद्ममुखीं परिणेतुम् इच्छन्तः ये ग्रीक् राजकुमाराः रूपधरगृहे वसन्तः तदीयां सम्पत्तिं स्वेच्छया व्ययीकुर्वन्तः आसन्। तान् सर्वान् पुत्रेण धीरमतिना सह मिलित्वा यमसदनं प्रेषितवान् सः। एतत् कार्यं साधयितुं रूपधरः केवलस्य पराक्रमस्य अवलम्बनं न कृतवान् आसीत्, अपि तु युक्तिम् अपि अवलम्बितवान् आसीत्। देवाः अपि रूपधरस्य साहाय्यं कुर्वन्तः आसन्, किन्तु एतावता अपि रूपधरस्य सर्वाणि कष्टानि अपगतानि इति न। तदनन्तरं यदा भवनस्य स्वागतप्रकोष्ठे महत् युद्धं प्रचलत् आसीत्, तदा पद्ममुखी स्वप्रकोष्ठे गाढनिद्रायां निमग्ना आसीत्। बहुकीर्तिः महता सम्भ्रमेण तस्याः प्रकोष्ठं गत्वा त्वरया ताम् उत्थाप्य, अये उत्तिष्ठतु तावत्। यस्मिन् काले सन्तोषेण नर्तनं करणीयम् आसीत्, तस्मिन् काले निद्रां करोति खलु भवती? किम् एतत्? भवत्याः पतिः दुष्टानां संहारं कृतवान् अस्ति। कष्टमयानि दिनानि अपगतानि, शीघ्रम् उत्तिष्ठतु तावत् इति अवदत्। एतत् श्रुतवत्याः पद्ममुख्याः क्षणकालं यावत् स्वकर्णयोः विश्वासः एव न जातः। अनन्तरं सा सम्भ्रमेण उत्थाय, विधिविलासाः नितरां विचित्राः, दुष्टानां संहारकः सः शूरः मया सर्वप्रथम द्रष्टव्यः इति उक्तवती। सा वृद्धया बहुकीर्त्या सह अधः आगत्य रूपधरस्य पुरतः मौनम् आसन्दे उपविष्टवती। तस्याः मुखे कापि भावना न दृश्यते स्म। तस्याः मौनं दृष्ट्वा रूपधरः आश्चर्यचकितः। दर्शनसमनन्तरम् एव महता सन्तोषेण एषा सम्भाषणं कुर्यात् इति चिन्तितवान् आसीत् सः, किन्तु अत्र सर्वं विपरीतम् आसीत्। अम्ब, भवती सचेतना उत शिलामयतां गता? चिरकालानन्तरम् उपस्थितं पितरं दृष्ट्वा अपि किमर्थं शिला इव उपविष्टवती अस्ति भवती इति धीरमतिः आक्षेपमिश्रितेन स्वरेण पृष्टवान्। वत्स, किं वदानि अहं? जीवने कष्टपरम्पराम् एव सम्मुखीकृतवत्याः मम हृदयं पाषाणायते। अत्र उपस्थितः भवतः पिता एव वा इति मया आदौ परीक्षणीयम्। भवत्पित्रा मया च ज्ञातानि रहस्यानि बहूनि सन्ति। तेषु एकं द्वयं वा यदि एषः वदेत् तर्हि एतस्मिन् अहं विश्वासं कुर्याम् इति उक्तवती पद्ममुखी। तदा रूपधरः पुत्रम् उक्तवान्, धीरमते, तां मा पीडयतु भवान्। सा कामं मा परीक्षतां नाम। परीक्षानन्तरम् एव सा जानातु अहं कः इति। मम एतादृशं वेशादिकं दृष्ट्वा सा चिन्तितवती अस्ति यत् अहम् अन्यः एव स्याम् इति। आदौ अस्माभिः स्वकर्तव्यविषये चिन्तनीयम्। वयं बहून् राजकुमारान् मारितवन्तः स्मः। तेषु एकस्य मरणात् अपि महती विपत्तिः सम्भाव्यते। तत् बान्धवाः आसन् मारयितुं प्रयत्नं कुर्युः एव। वयं तु इथाकास्थान् प्रमुखयुवकान् मारितवन्तः स्मः। एतस्य परिणामः कीदृशः भवेत्, तदर्थं किं करणीयम् इति एतत् क्षणे एव चिन्तयित्वा योग्यः मार्गः आश्रयणीयः इति। इदानीं किं करणीयम् इति भवान् एव वदतु। उपायचिन्तने भवान् एव खलु अद्वितीयः इति उक्तवान् धीरमतिः। अस्तु नाम, आदौ वयं स्नानं कृत्वा नूतनवस्त्राणि धाराम। ततः नाट्यगानादिकम् आरम्भणीयम्। एतत् श्रुत्वा जनाः चिन्तिष्यन्ति यत् अत्र विवाहः अन्यः कोऽपि कार्यक्रमः वा प्रचलत् अस्ति इति। यावत् युवकानां मरणस्य वार्ता अन्यैः ज्ञायते, ततः पूर्वम् एव अस्माभिः इतः निर्गन्तव्यम्
अन्यत्र सुरक्षिते स्थले आश्रयः प्राप्तव्यः च इति उक्तवान् रूपधरः। अनन्तरं रूपधरस्य सूचनायाः अनुगुणं सर्वे स्नात्वा वस्त्राभरणादीनि धृत्वा नाट्यम् आरब्धवन्तः। एतत् श्रुत्वा जनाः चिन्तितवन्तः, अद्य एषा योग्यं वरं चितवती इति भाति। पतिः देशान्तरं गतः न प्रत्यागतः इत्यतः वराकी एषा अनन्यगतिकया पुनर्विवाहम् अङ्गीकृतवती अस्ति इति। रूपधरः स्नानादिकं समाप्य यथा योग्यं वस्त्रादिकं धृत्वा नवत्वं प्राप्तवान्। ततः पत्नीम् उद्दिश्य, कीदृशी गृहिणी भवति? 20 वर्षाणाम् अनन्तरं प्राप्तस्य अपि मम सेवां सम्यक् न करोति एव भवति। यदि अन्या स्यात् तर्हि कियन्तं सन्तोषं प्राप्तवती स्यात् इति उक्त्वा वृद्धदासीम् उद्दिश्य, भोः, मह्यम् अपि एतस्याः पार्श्वे एव शय्यां सज्जीकरोतु इति उक्तवान्। तदा पद्ममुखी दासीम् उद्दिश्य, एतं मञ्चं पार्श्वे स्थापयित्वा तदुपरि शय्यां प्रसारयतु भवती इति सूचितवती। एतत् श्रुत्वा अत्यन्तं कुपितः रूपधरः, मम मञ्चः केन स्पृष्टः? सः अन्यत्र नयनयोग्यः न आसीत् खलु? कः तस्य वैशिष्ट्यं नाशितवान् इति पृष्टवान्। वस्तुतः तस्य मञ्चस्य अपूर्वं वैशिष्ट्यम् आसीत्। रूपधरः यदा तत्र गृहं निर्मितवान् तदा तत्र कश्चन वृक्षः आसीत्। वृक्षच्छेदानन्तरं सः मूलकाण्डकभागः तत्रैव अवशिष्टः। तं मञ्चस्य पादत्वेन परिकल्प्य अन्यान् 3 पादान् परिकल्प्य मञ्चं सज्जीकृतवान् आसीत् रूपधरः। मञ्चस्य एतत् रहस्यम् एषः जानाति वा न वा इति परीक्षितुम् एव पद्ममुखी उक्तवती आसीत्, मञ्चम् अन्यत्र नयतु इति। रूपधरस्य वचनस्य श्रवणात् सा नितरां सन्तुष्टा। सा झटिति रूपधरस्य पादौ गृहीत्वा अश्रूणि स्रावयन्ती, आर्यपुत्र, अलं कोपेन मां कोऽपि वञ्चयेत् इति भीतिः आसीत् मम, अतः एतत् सर्वं कृतवती इति उक्तवती। पत्यां जातं परिवर्तनं दृष्ट्वा रूपधरः नितरां सन्तुष्टः। तस्यां रात्रौ पत्युः अनुभवं सर्वं श्रुतवती पद्ममुखी। प्रातः एव रूपधरः रक्षणाकवचं धृत्वा धीरमतिम् उत्थाप्य तम् अपि आत्मना सह नीतवान्। यथा अन्ये न जानीयुः तथा उभौ अपि नगरतः प्रस्थितवन्तौ। उभौ अपि रूपधरस्य पितुः पिङ्गलस्य समीपं गतवन्तौ। पूर्वं यः धनिकः आसीत् सः पिङ्गलः इदानीं सस्यानि वर्धयन् महता कष्टेन जीवति स्म। पाकसज्जतां कुर्वन्तु इति रूपधरः कर्मकरान् उक्त्वा वाटिकां गतवान्। वाटिकायां वृद्धः पिङ्गलः कञ्चित् वृक्षं परितः गर्तं कुर्वन् आसीत्। तेन धृतं युतकम् अत्यन्तं मलिनम् आसीत्। तादृशस्थितौ स्थितं पितरं दृष्टवतः रूपधरस्य नेत्राभ्याम् अश्रूणि आगतानि। अनुक्षणम् एव सर्वे विषयाः वक्तव्याः इति सः चिन्तितवान्। परन्तु मम परिचयं पिता प्राप्नुयात् उत न इति परीक्षितुम् इच्छन् सः पितुः समीपं गत्वा, किं तात, भवान् वाटिकायाम् उत्तमरीत्या सस्यानि वर्धितवान्, परन्तु भवान् तु एवं मलिनः अस्ति। भवतः सेवया भवदीय स्वामी तृप्तः नास्ति वा इति पृष्टवान्। वत्स, भवान् कः? भवान् कुतः आगतवान् इति तं पृष्टवान् पिङ्गलः। अहं देशसञ्चारं कुर्वन् भवामि। 5 वर्षेभ्यः पूर्वं रूपधरः नाम कश्चित् मया मिलितवान् आसीत्। सः अस्मिन् देशे एव वसति स्म इति अहं श्रुतवान्। सः पुनः मेलिष्यति चेत् तस्मै उपायनं दास्यामि इति उद्देशेन अहम् अत्र आगतवान् अस्मि इति पिङ्गलम् उक्तवान् रूपधरः। स्वपुत्रस्य नामश्रवणमात्रेण एव पिङ्गलः उच्चैः रोदनम् आरब्धवान्। तद्दृष्ट्वा आर्द्रहृदयः रूपधरः पितरम् आलिङ्ग्य, तात, अहम् एव भवतः पुत्रः रूपधरः। भवान् इतः परं रोदनं मा करोतु।
विंशतिं वर्षाणि यावत् कष्टम् अनुभूय आगतवान् अस्मि अहम्। मम गृहे स्थित्वा ये दुष्टाः मम पत्नीं पीडयन्ति स्म तान् मारयित्वा आगतवान् अस्मि अहम् इति उक्तवान्। भवान् किमर्थं तथा कृतवान्? एतस्य परिणामः घोरः भवेत्। इथाका जनाः अन्यदेशीयानां साहाय्यं स्वीकृत्य भवन्तं मारयितुं प्रयत्नं करिष्यन्ति इति पिङ्गळः भयेन उक्तवान्। तदा रूपधरः, तात, भवान् भीतः मा भवतु, पाकः सिद्धः स्यात्, भोजनं करिष्यावः तावत् इति वदन् पितरं गृहम् आनीतवान्। गृहे वराहपालकः अजपालकश्च पाकं सज्जीकृतवन्तौ आस्ताम्। स्नानं कृत्वा आगतवन्तं दृढकायम् आजानुबाहुं पितरं दृष्ट्वा रूपधरः तृप्तिं सन्तोषं च अनुभूतवान्। अनन्तरम् उभौ अपि भोजनं कृतवन्तौ। एतावती काले रूपधरेण कृतां संहारवार्ताम् इथाका नगरे सर्वे ज्ञातवन्तः आसन्। केचन जनाः कोलाहलं कुर्वन्तः रूपधरस्य गृहं परितः स्थितवन्तः। केचन सम्बन्धानां शवम् अपि नीतवन्तः। दूरप्रान्ततः आगतानां शवान् नौकायाम् आरोप्य तेषां देशं प्रति प्रेषितवन्तः। अनन्तरं नगरे सर्वत्र सभाः आयोजिताः। दुर्बुद्धेः पिता मित्राणि रूपधरः भयङ्करं मारणहोमम् एव कृतवान्। पूर्वं यदा सः युवकैः सह युद्धार्थं नौकया गतवान् तदा नौकाः एव नष्टाः। नगरं प्रति आगमनानन्तरम् अपि सः एकाकी सन् अन्यान् युवकान् मारितवान्। एतादृशः दुष्टः प्रथमम् एव मारणीयः। अस्माकं पुत्रान् मारितवन्तं रूपधरं यदि वयं न मारयेम तर्हि तत् अस्माकं वंशस्य अपमानाय भवेत्। प्रतीकारार्थं मया तु प्रयत्नः क्रियते एव। ततः वीरस्वर्गः वा प्राप्येत मरणं वा, येषोऽहं युद्धार्थं प्रस्थितः अस्मि इति उक्तवान्। तस्य वचनानि श्रुत्वा तत्र स्थितानां सर्वेषां नेत्राभ्याम् अश्रूणि आगतानि। परन्तु तस्मिन् समये एव कश्चित् जनः तत्र आगतवान्। रूपधरः तम् एकं न मारितवान् आसीत्। सः सभाम् उक्तवान्, प्रजाः, मम वचनं शृण्वन्तु कृपया। तस्मिन् मारणहोमे अहम् अपि आसम्। रूपधरस्य पार्श्वे स्थितवतीं बुद्धिमती देवीम् अहं प्रत्यक्षं दृष्टवान् अस्मि। दैवनिर्णयेनैव सः मारणहोमः प्रवृत्तः। अतः पुनः अस्माभिः युद्धं क्रियते चेत् तत् उचितं न भविष्यति इति उक्तवान्। तस्य वचनानि तत्रत्याः सर्वे अपि अङ्गीकृतवन्तः। तेषु कश्चित् वृद्धः उत्थाय, जातम् एव, पुनः अन्यः मारणहोमः किमर्थं करणीयः? एतां घटनाम् अत्रैव समापयिष्यामः। मूलतः भवतां पुत्रैः एव अपराधः कृतः। तादृशदुष्कार्याः मा कुर्वन्तु इति पूर्वमेव ते सूचिताः आसन् मया। परन्तु मम वचनं धिक्कृत्य भवतां पुत्राः रूपधरः न प्रत्यगमिष्यति इति धैर्येण तस्य गृहं गत्वा सम्पत्तिं लुठितवन्तः। तस्य पत्नीम् अवमानितवन्तः च। तदर्थं ते यथोचितं दण्डनम् अपि अनुभूतवन्तः। अत्र रूपधरस्य दोषः कोऽपि नास्ति इति उक्तवान्। एतत् वचनं श्रुत्वा इतोपि सन्तुष्टाः जनाः सभातः गतवन्तः। केचन जनाः प्रतीकारार्थं सिद्धाः अभवन्। दुर्बुद्धेः पितुः नेतृत्वेन ते आयुधानि गृहीत्वा प्रस्थितवन्तः। यावत् ते पिङ्गलस्य गृहस्य समीपम् आगताः तावता रूपधरः तस्य सेवकाः च आयुधानि स्वीकृत्य तान् सम्मुखीकर्तुं सिद्धाः आसन्। धीरमतिः पितरम् उक्तवान्, तात, भवान् इदानीं मम पराक्रमं पश्यतु इति। तदा पिङ्गलः महता आनन्देन, हे भगवान्, अद्य अहं सन्तुष्टः अस्मि। मम पुरतः एव पराक्रमेण युद्धं कुर्वन्तं मम पुत्रं पौत्रं च पश्यन् अस्मि इति उक्तवान्।
ततः सः एकं बाणं दुर्बुद्धेः पितरं लक्ष्यीकृत्य क्षिप्तवान्, यतस्मात् दुर्बुद्धेः पिता भूमौ पतितवान्। रूपधरः तस्य पुत्रः च अन्येषाम् उपरि आक्रमणं कुर्वन्तौ। तावती काले इथाका प्रजाः एतं मारणहोमं स्थगयन्तु इति बुद्धिमती देव्याः वाणी श्रुता। अनुक्षणम् एव सर्वे स्तम्भीभूताः, तेषां हस्तेभ्यः आयुधानि अधः पतितानि। रूपधरस्य द्वेषिणः सर्वे नगरं गतवन्तः। अनन्तरं रूपधरस्य शत्रुभयम् एव न आसीत्। सः पत्नी पुत्र पित्रादिभिः सह सुखेन जीवितवान्। समाप्तम्।